गजाननं भूतगणादिसेवितं कवित्यजम्बूफलचारुभक्षणं उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजं लीलामृगस्यामलकोमलाङ्गं सीतासमारोपितवामभागं पाणौ महासायकचारुचापं नमामि रामं रघुवंशनाथं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयोतमभ्यं श्रीरामदूतं शरणं प्रपद्ये। ॐ ब्रह्मामुरारिस्त्रिपुरान्तकारि भानुशशे भूमिसुतोऽधश्च गुरुश्च शुक्रः सविताहुकेतवे सर्वे ग्रहाः सात्विकता भवन्तु। ॐ विद्युत्तामसमप्रभां मृगपतिस्कन्धस्थितां भीषणां कन्याभिक्करबालकेकविलसध्वस्ताभिलाषेवितां हस्तैषकर्कदाशिखेटविशिखां चापं गुणं तर्जनीं विभ्राणां शशिधरां दुर्गां त्रिनेत्रां भजे। ॐ पाञ्चम्यः सरस्वती कपिलविष्णुरोदसः सरस्वती पाञ्चधासो देशे भवसरिता। ॐ पूर्वाशास्त्री गङ्गादि सर्वतीर्थेभ्यो नमः गङ्गादि सर्वनदीभ्यो नमः आवाहयामि स्थापयामि। ॐ अपवित्रः पवित्रो वा